अथ अष्टाविंशोऽध्यायः गोभिल उवाच अनन्तकोटिब्रह्माण्डनायकाय नमो नमः निलयाय नमो नमः महावैकुण्ठवासाय ब्रह्मणेते नमो नमः भारपीडितभूदेवी प्रार्थिताय नमो नमः देवकी परमानन्दबालकाय नमो नमः वसुदेव परश्व विग्रहाय नमो नमः यमुना वेगसंहारि चरणाय नमो नमः वर्षत्रायितनागेन्द्रवलिताय नमो नमः यशोदापार्श्वविन्यस्त माणिक्याय नमो नमः कुटिलालकसंव्याप्त सुमुखाय नमो नमः कटाक्षवीक्षणाकृष्ट त्रीजनाय नमो नमः मन्दस्मितमुखाम् भोज सुन्दराय नमो नमः पूतनाप्राणसंहार क्रीडनाय नमो नमः शरणाग्रेण निर्धूत शकटाय नमो नमः तृणीकृतृणावर्त तनुजाय नमो नमः गोष्ठाङ्गनेषु सानन्दं रिङ्गणाय नमो नमः ललन्ति रत्नशोभि ललाटाय नमो नमः दधिभाण्डमुखन्यस्तः कराब्जाय नमो नमः नवनीतरसालिप्त विग्रहाय नमो नमः उलूखले दामबद्ध जठराय नमो नमः यमनार्जुनभूजात भञ्जनाय नमो नमः नवनीत क्षीर तस्कराय नमो नमः यश्वादायै विश्वरूप दर्शकाय नमो नमः नन्दगोपानन्दकर प्रेमिकाय नमो नमः जगदानन्ददानेक सुव्रताय नमो नमः गोरक्ष नमः दीक्षिताय नमो नमः कौशेय कञ्चुकोष्णीष भूषिताय नमो नमः मनः यागरुगन्धेन रुषिताय नमो नमः सिन्दूरबिन्दुसम्राजि ललाटाय नमो नमः कज्जलालिप्तसंलोल लोचनाय नमो नमः कुटिलालकसंशोभि कुण्डनाय नमो नमः विग्रहाय नमो नमः मयूरपिञ्छमकुटदारिणे ते नमो नमः त्रिभङ्गि ललिताकार सुंदराय नमो नमः मंदस्मित मुखाम्बोजे मोहनाय नमो नमः काटिशो कौशेय वसनाय ये वजना ये नमो नमः गुप्ति जनपरिश्रवते वक्षसेते नमो नमः लीला यश्चिम करेना भी विभ्रते नमो नमः राधिकां सो परिण्यस्ते करार ्याय नमो नमः प्रत्यालीढस्तिधिन्यस्ते शरणाय नमो नमः चम्पकणोकहर्छाया निलयाय नमो नमः शरच्चन्द्रमुखानन्दे शीतलाय नमो नमः स्निग्धप्रावुर्घनश्याम शरीराय नमो नमः गो गोपगोपी गोवत्स मध्यगाय नमो नमः मुरलीगानसम्मुग्ध गोकुलाय नमो नमः मुनीनामपि सिद्धानां मोहनाय नमो नमः मणिमञ्जीर गमनाय नमो नमः कालीय नटनाय नमो नमः कालिन्दी कालिन्दीतटसञ्चार रसिकाय नमो नमः कन्यकाजनवस्त्रापहारिणे ते नमो नमः यज्ञपत्नी यज्ञपत्नीगणैर्नित्यं पूजिताय नमो नमः प्रलंबधधेुका गोवर्धन महाशैल दारिणे ते नमो नम नीजन मनोहरी विग्रहाय नमो नम महिमंडल व्या मन्मथय नमो नम रासनाट्य चमत्कार रंजगाय नमो नम गोपी गीतसानन्द श्रवणाय नमो नमः राधादररसा मोदय मूर्छिताय नमो नमः राधाकटाक्षमात्रेण मोहिताय नमो नमः राधा नाम रसासिक्त वचनाय नमो नमः राधा सौन्दर्यरसिकै नयनाय नमो नमः राधा भावरसोन्मत्तः हृदयाय नमो नमः राधाप्रेमामृतप्राप्त जीवनाय नमो नमः राधालिङ्गनसञ्जात पुलकाय नमो नमः राधाचरित्रश्रवण तोषिताय नमो नमः राधा कोपेन तर्जिताय नमो नमः राधा रावन सामर्थ्य पंडिताय नमो नमः राधिका चरणा लक्त रंजिताय नमो नमः राधा नम राज्जल श्याम नमो नमः राधा संलाप सानंद सानंदषणा नमो नमः राधाचुबितिबोष्ठ वा नो नम लिंगित विस्तीर्ण वक्षसे नमो नम रासनाट्य रनंदोलुपा नमो नम कालिंदी जलकोल कुकुराय नमो नम अक्रूरभक्ति मदन्नाय नो नम चंदन लिप्तांग सुंदराय नमो नमः मालाकारमनोपीष्ट वरदाय नमो नमः मल्लमुष्टिकचानूर संहाराय नमो नमः कंसकुञ्जनसंहारे मृगेन्द्राय नमो नमः सौन्दीपनि सकृत् प्रोक्तः शास्त्रज्ञाय नमो नमः गोपीनां निजसन्देश प्रेषकाय नमो नमः उद्धवानि संदेश संतुष्टाय नमो नमः मधुरा नगरी नारी मानिताय नमो नम मुझुकुंदत स्त्रोत्र मुदिताय नमो नमः द्वारपुरसाम्राज्य स्थापय नमो नम सर्वयादवीरा आश्रिया नमो नम स्वयंवरातभ संयुक्ताय नमो नमिणी नायकाय नमो नम प्रद्युनादुश्रेष्ठ जनकाय नमो नम बाणासुर भुजच्छेद विक्रमाय नमो नमः शरणागत पाञ्चाली रक्षकाय नमो नमः स्वच्छन्दं कृतकौन्तेय सारथ्याय नमो नमः कुरुक्षेत्रमहायुद्ध साक्षिणे ते नमो नमः धर्मपुत्रमहाराज स्थापकाय नमो नमः कुशेलविप्रदारिद्र्य नाशकाय नमो नमः दक्षिणद्वारकाक्षेत्रे वासिने ते नमो नमः हे माब्जनायिका देवी नायकाय नमो नमः चम्पकारण्यसञ्चार रसिकाय नमो नमः शरणागतवात्सल्य निलयाय नमो नमः श्रीमते राजगोपालस्वामिने नमो नमः श्रीसद्गुरुरुवाच एवं प्रसन्नहृदयो गोपिलस्तु महात्मनिः संस्तूय राजगोपालं गद्गदस्तिमितो भवते गोपालस्तं समानीय वचो मधुरमब्रवीते वरं वृणिष्व भद्रं ते इति भक्तजनप्रियः क्षेत्रेऽस्मिन् राजगोपाला यावच्छन्द्र दिवाकरं प्रसन्नो

तत्रैव मन्दिरे कृष्णं प्रतिष्ठितं यदा विधी पूजयामस गोपालं लोकानुग्रहकांक्षया अध्यापि दृश्यते कृष्णः तत्र गोभिल पूजितः गोपालं चम्पगारण्ये गोभिरेण अर्चितं हरिं दृष्ट्वा दर्शनमात्रेण परमानन्दमप्नयात् श्री हरे नम श्री हरे नम श्री हरे नम गोविंदा गो गोविंद गोविंद श्री श्री कृष्ण प्रेमी महाप्रभु विरचि दे, दिव्य देश भवे भव तृतीय भागे चंपकारण्य महात्म्यंशोध्या जय बोलो प्रेमी केंद्र सद्गुरु महाराज की जय